Christmas time and the Christmas celebrations are in the air. So I wish all of my friends Merry Christmas. Before I start my dance, and I want to align myself to Lord Krishna's consciousness. Charunamardhanam Devaki Paramanandam Krishnam Vande Jagadgurum Sri Krishnam Vande Jagadgurum. Om Shri Paramatmane Namaha. Shrimad Bhagavad Gita Atah Panchadashodhyayah. Shri Bhagavanu Vacha Urdhvamulamadasyakam Ashwattham Prahuravyayam Chandansi Yasya Parnani Yastau Veda Savedavid Adashchodam Prasrutastasya Shaka Guna Pravruta Vishaya Pravalaha Adascha Mulananu Santatani Karmanubandhini Manushaloke Narupamasyeha tatopalabhyate Nanto na chardim na cha sampratishta Ashwatthamenam suvirudamulam Asanga shastrena dridena chitva Tattaf padam tat parimargitavyai Yasmin gata na nivartanti bhuyah Tamiva chadyam purusham prapadye Yattaf pravrutti prasruta purani Nirmana moha jita sanga dosha Adhyatma nitya vinivrutta kamaha Dvandvair vimukta sukha dukha sanjair Gacchanta muda padamavyayantar न तद्भासयते सूर्यो न शशांको न पावकः यद्गत्वा न निवर्तन्ते तत्ताम परमं मम ममैवांशो जीवलोके जीवभूतः सनातनः मनःषष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरे यदवाप्नोति यच्चाप्युत्क्रामतीश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयात् श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमिव च अधिष्ठाय मनश्चायो विषयानुपसेवते उत्क्रामन्तं स्थितं वापि पुञ्जानौ वगुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यतन्तोऽप्यकृतात्मानो नैनं पश्यन्त चेतसः यदादित्यगतं तेजो जगद्भासयते किलं यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकं गामाविश्य च भूतानि धारयाम्यहमोजसा पुष्णामि चौषधि सर्वास् सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्न चतुर्विधं सर्वस्य चाहं हृदि सन्निविष्टो मत्तस्मृतिज्ञानमपोहनं च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृद्वेदविदेव चाहम् द्वाविमौ पुरुषौ लोके क्षरश्चाक्षर एव च क्षरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते उत्तमः पुरुषस्त्वन्यः परमात्मेत्युदाहृतः यो लोकत्रयमाविश्य विवर्तव्यय ईश्वरः यत्माक्षरमतीतोऽहम् अक्षरादपि चोत्तमः अतोऽस्मि लोके वेदे च प्रतितः पुरुषोत्तमः यो मामेवमसम्मुक्तो जानाति पुरुषोत्तमं स सर्वविद्भजति मां सर्वभावेन भारत ह्यतमं शास्त्रं तं मया नघ एतद्बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे
पुरुषोत्तमयोगो नाम पञ्चदशोऽध्यायः। श्रीकृष्णनमस्तु। योगेशं सच्चिदानन्दं वासुदेवं व्रजप्रियं धर्मसंस्थापकं वीरं कृष्णं वन्दे जगद्गुरुं। श्रीकृष्णं वन्दे जगद्गुरुम्।